जल, जल एतानि एतानि पाद्यादि पाद्यानि एकवर्ग एकवर्ग पञ्चदेवताभ्यो नमः। एतानि पाद्यानि पञ्चदेवताभ्यो नमः। एतानि पाद्यानि पञ्चदेवताभ्यो नमः। जानन्तूल इदमनुलेपनम् इदमनुलेपनं सूर्यादि पञ्चदेवताभ्यो नमः। इदमनुलेपनं सूर्यादि पञ्चदेवताभ्यो नमः। इदमनुलेपनं सूर्यादि पञ्चदेवताभ्यो नमः। अक्षतं सूर्यादि पञ्चदेवताभ्यो नमः। फूल इदं पुष्पं सूर्यादि पञ्चदेवताभ्यो नमः। কত গায়ে দিন ওই দিক দীপো লেপি। इदं पुष्पं सूर्यादि इदं पुष्पं सूर्यादि पञ्चदेवताभ्यो नमः। इदं पुष्पं सूर्यादि पञ्चदेवताभ्यो नमः। जल एतानि गन्धपुष्प धूप दीप ताम्बूल यथा भाग नाना विधि नैवेद्यानि सूर्यादि पंचदेवताभ्यो नमः। इदम् आचमनीयं सूर्यादि पंचदेवताभ्यो नमः। कल्जुरु एक पुष्पांजलि एक पुष्पांजलि सूर्यादि पंचदेवता श्री विष्णवे नमः। चानन्तूल इदमनुलेपनं भगवते श्री विष्णवे नमः। इदमनुलेपनं भगवते श्री विष्णवे नमः। भगवते श्री विष्णवे नमः। तुलसीपात्र इदं तुलसीपत्रं भगवते श्री विष्णवे नमः। विष्णवे नमः। हेलो। पुष्पं भगवते श्री विष्णवे नमः। इदं पुष्पं भगवते हाँ? श्री विष्णवे नमः। इदं धूप दीप ताम्बूल स्थाभाग नानाविधि नैवेद्यानि ओम भगवते श्री विष्णवे नमः। ओम इदमाचमन्यं भगवते श्री विष्णवे नमः। हाँ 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 हाँ। बंद कर। एक पुष्पांजलि ओम भगवते श्री विष्णवे नमः। गायत्री मंत्र पढ़ लिया। ओम है ना? जल में ओम सूर्यादि पंचदेवता ओम सूर्यादि पंचदेवता पूज स्थानं गच्छ भगवान विष्णु पूज स्थानं गच्छ। दुनूमे से जल लऽ कऽ स्पर्श कऽ लिअ। आब ओ आबै छै, की करबै, सुतल पर कराइए देबै। काश्यप गोत्र। काश्यप गोत्रस्य। काश्यप गोत्रस्य। गोत्रस्य। पिताजी के नाम लेली। श्री सुरेंद्र नारायण। पार्वण। पार्वण। श्राद्धम महं करिष्ये। महं करिष्ये। हाँ। कुछो राखि देबै? नहीं। हाँ। हाँ, फेरो तिल फूल लिअ। तिल। ओम। ओम। ओम अद्य। अद्य। विश्वे देवा। विश्वे देवा। मनम आसनम गो नमः होइया। दीप के कता, दीप के कता, ओम मार। हाँ, ओके। हाँ, फेरो लिअ तिल फूल। ओम ओम। अद्य। अद्य। काश्यप गोत्र। काश्यप गोत्र। ओ कुछ राखि मोड़ा लिअ। ओम। ओम। अद्य काश्यप गोत्र। काश्यप गोत्र श्री सुरेंद्र नारायण मनम आसनम ते सुधा। ते स्वधा। हाँ, फेरो लिअ। ओम। ओम। अद्य। अद्य। वत्स गोत्र। वत्स गोत्र भोला झा। इदमनम। इदमनम। आसनम। आसनम ते स्वधा। फेरो लिअ तिल। ओम अद्य। अद्य। विश्वे देवा। विश्वे देवा। आगन्तो। आगन्तो। सुनियन्तां। सुनियन्तां। मम। मम। इवम। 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 ओम। ओम। जगोसी। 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 अवया रति ऊपर दो दियो। रति। जेना आब सब भऽ जाय, बाती जकाँ कऽ लिअ सब, सब एके बेर भऽ गेलै। हँ। तिल लिअ। ओम। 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 असयन्तु। असयन्तु। सुनिधं समिधं समिधं। कुशनितं आवायाम। आवायाम। पितॄणां हविको। हविको अतव्यः। अतव्यः। तिल लिअ। ओम अपहता असुरा रक्षा गम श्री। कॉल जोड़ी। ओम। ओम। अयन्तु अयन्तु। पितरः। पितरः। सुरस्य। सुरस्य। अग्नि पापा पार्थिव अस्मिन् यज्ञ। यज्ञ। शोधाय। शोधाय। भवन्तो ध्रुवन्तः ध्रुवन्तु। जीवन्तु। जल लिअ। ओम। ओम। जगोसी। जगोसी। जगोसी अवयः रति। रवि। दियौ। इल्य ओमा तिलोसि सोमा देवतो गोवसा देव निर्मतः पृथक् शोधाय पितॄणां लोकानां प्रणय दधि चानन दुनू उठाओ हाथ पर झाँको। ओम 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 या दिव्या आप पश्या संभ्रज अंतरिक्ष उत पाद आप शिवा स्वगं स्वेना शोभा भवन्तु। राख। कैमरा बंद करके नेट बंद कर। स्वधा लिया फिर इदमन्नं इदमन्नं मेतद गोस्वामी पितृभ्यो नमः। पितृभ्यो नमः। कल जोड़ो ओम ओम मधुबाता ऋतायति मधु श्रियंता सिंधवा मधुमानो वनस्पति भूमांग अस्तु अस्तु। सूर्यो माधवी गाभो भवन्तु हो। एक पर हाथ उठो। एगो हाथ तर में दियो। ओम पृथिवी ते पात्रं ब्राह्मणस्य मुखे अमृतम् अमृतं जीवं स्वाहा इदं विष्णुचक्रमे त्रेधा निरधे पदं समृष्ट पाग्वं श्री ओम कृष्ण कव्यामिदं रक्ष मोदिनं इदमन्नं इमा आप जलम इमा आप घी में देखियो कतो घी घी जमे नहीं। बंद कर। जगोसी अभया ऋतिः कल ओम मधुबाता ऋतायति मधु श्रियंता सिंधवा मधुमानो मधुमानो मधुमानुवं रज मदोद्यस्तो पिता मधुमानो बृहस्पति भूमां अस्तो सूर्यो माधवी गावो भवन्तु ॐ मधु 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 ॐ अनेन क्रियायिनं विधिनं यत् भवेत् भवेत् तत् सर्वं इच्छतमस्तु। गायत्री।